परमजी शक्तितः 2024 अक्टूबर मासः सफलः अभवत्। अत एव मासिक परमनिवेदनः पप्रवा 1तः 8पर्यन्तं परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदं शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। परम जी, अस्मिन् परम निवेदने स्वस्यं दिव्यं शक्तिं ददातु। अक्टूबर मासे मम कृते च पितृवाय कृते लाभप्रदं कृत्वा अस्मिन् मासे मम व्यवसाये, व्यापारे, कृषिक्षेत्रे, पशुपालने, नौकरीकार्ये अधिकां सफलतां ददातु। अहं स्वदेशं समृद्धं कर्तुम् इच्छामि। अधिकं धनम् आगच्छति, न्यूनः व्ययः तत्कुरु। धनस्य सम्यक् उपयोगः करणीयः। P3Y प्रचारः अहम् अपि व्ययं करिष्यामि। धनेन प्रगति तथा व्यापारे प्रगति कृत्वा अपि अहं परमजी सम्मुखे च सर्वदा विनयशीलः भविष्यति। तथा च P3Y कृते समयं गृह्णामि। चार्टर्ड अकाउण्टण्ट् इत्यादयः मम पक्षे एव तिष्ठन्ति। आयवृद्धि P3Y कक्षायां भागं गृह्णात्। मम भौतिकविकासः शीघ्रं भवतु। मम लक्ष्याणि सिद्धानि भवन्तु। मम लम्बितं कार्यं शीघ्रं सम्पन्नं कुर्वन्तु। अक्टूबर मासे अहं यत् पत्र करोमि तत् अन्येषां कृते प्रेरयामि। तानि सर्वाणि मनोरथानि साकारं कुर्वन्तु, यशः ददातु। अहम् अतीव उत्तमं P3Y अभियानकः भवितुम् इच्छामि। परमजीस्य प्राणिनः च अन्वेष्टुम् इच्छामि। मिशन समृद्धि P3Y शक्ति अंतर्गत मम क्षेत्रस्य अन्तः सप्ताहे 1तः 10 घण्टापर्यन्तं जनानां कृते गुड्लक् पत्रकार्ड् प्रदास्यामि। अहं प्रति बुधवासरे, मासस्य अन्तिमबुधवासरे च मम प्रचारकार्यस्य सूचनां डॉक्टर अजिताय करिष्यामि। अहं कृषकान् वक्ष्यामि। P3Y शक्त्या अधिकं सस्यं भविष्यति। पशूनां दुग्धस्य वृद्धिः भविष्यति। गुणवत्ता वर्धते। महत् लाभः भविष्यति। साहसं ददातु। अज्ञातजनानां कृते P3Y इत्यस्य प्रचारार्थ साहसं ददातु। P3Y इत्यस्य रक्षणं कुर्वन्तु। चोरान् दुष्टान् च वर्गात् दूरं स्थापयन्तु। अहं प्रामाणिकः, आज्ञाकारी, वीरः P3Y कर्ता अस्मि। अन्येषाम् अपि करिष्यामि। अक्टूबर मासे अस्मिन् हेमन्त ऋतौ शरीरं मनः च स्वस्थं तिष्ठति। रोगप्रतिरोधकशक्तिः वर्धते। शीत, उदरसमस्या इत्यादयः रोगः न भवेयुः। यदि रोगः भवति तर्हि पप्रजलात् दूरं तिष्ठन्तु। मासस्य अन्तिमे रविवासरे रोगनिवारण P3Y कक्षायां भागं गृह्णात्। मनः च मम कृते P3Y कृते सुखी कुरु। अहं नित्यं परमयोगं करिष्यामि। प्रतिदिनं 3 वारं परमयोगं, 3 वारं वा अधिकवारं विशेष परमयोगं च करिष्यामि। सद्बुद्धि वर्धयन्तु। सम्यक् शीघ्रं च निर्णयं कुर्वन्तु। अग्रे गच्छामि। मनसि दोषान् अपसारयतु। परमध्याने दिव्यः अनुभवः भवतु। ऊर्जावान् उत्साही च तिष्ठतु। न्यूनसमये अधिकं कार्यं कुर्वन्तु। मया जनहिताय P3Y सार्वजनिककार्यमपि कर्तव्यम्। अहं शुक्रवासरे परमजी ध्यान कक्षायां भागं गृह्णामि। अक्टूबर मासे P3Y इत्यस्य तार्किकप्रचारार्थ विशेष बुद्धिं शक्तिं प्रदत्तम्। अहं जनानां वक्ष्यामि, भवतः ईश्वरे धर्मे विश्वासं कुर्वन्तः भवन्तु। परन्तु P3Y इत्यस्य शक्तिना यत्किमपि लम्बितं कार्यं सम्पन्नं भविष्यति। रोगाः राहतं प्राप्नुयुः। आयः च वर्धते। दैनिक, साप्ताहिक च ऑनलाइन P3Y THF अथवा अन्य शाखा चेनलेषु P3Y कक्षासु भागं गृह्णात्। अहं देशे विश्वे च विपत्तिग्रस्तानां
जनानां कृते गुड्लक् पप्रकार्ड् प्रदास्यामि। पप्र परं योगं च पाठयिष्यामि। अहं जनान् पृथ्वीराज इत्यस्य त्रीणि महान् सिद्धान्तान् वदन् एव भविष्यति। एकं सत्यं पृथ्वीराज शक्तिः कार्यकर्तव्यं। विश्वे एतादृशी विधिः नास्ति यस्मिन् पृथ्वीराज शक्तिः न चालिता। द्यौ पात्रता प्रामाणिकता आज्ञापालन वीरता। हसन भव मां हसन भव। पृथ्वीराज कक्षासु उपस्थिताः भवन्तु। उमरगामं गच्छन्तु। त्रय जयघोष। उपदेशं विना मोक्षः नास्ति। मम कुटुम्बे सुखं शान्तिश्च वर्धते। मया अनावश्यक क्रुद्धं न कर्तव्यं। बालकाः अग्रे गच्छन्ति उत्तमाः भवन्ति। तेषां सम्यक् मार्गदर्शनं प्राप्नुवन्तु। उत्तमं सङ्गतिप्रदत्वम्। अध्ययनेषु स्मृतिशक्तिं वर्धयन्तु। परीक्षायाम् उत्तमाः अङ्काः प्राप्ताः। मम बुद्धिं ददातु। बालकान् पृथ्वीराज इत्यस्य 16 मूल्यानि दत्त्वा सत्यं शिक्षयतु। अहं कुशलं छात्रं प्रतिदिनं परं निवेदनं पाठयिष्यामि। परं विद्यामन्त्रस्य दीक्षां प्रदास्यामि। गृहे धनवृद्धिहेतु परं लक्ष्मीमन्त्रस्य दीक्षा अपि करिष्यामि। पृथ्वीराज गर्भगीता इति पठिष्यामि। पितृभ्यः शान्तिं ददातु। पितृदोष वास्तुदोष सर्वदोषहरे। पनोति ग्रहाणां दुष्प्रभावः। शत्रुस्य दुष्टदृष्टिः हानिकारकसङ्गतिः। भूताः आर्थिकसमस्याः दुर्घटनाभ्यः अग्निः भूकम्पः तूफानः प्राकृतिकविपदाः नकारात्मकविचाराः इत्यादयः बाधाभ्यः मम परिवारस्य च रक्षणार्थम् उमरगां PDME यात्राकक्षायां भागं गृहीत्वा पूर्वजानां शान्तिः भवति। गम्भीरस्थितिः न उत्पद्यते। यदि आगच्छति तर्हि अहं पृथ्वीराज शक्तिना सह पारं करिष्यामि। उमरगामे परमजीनां PDME शक्ति कुम्भशक्ति स्थापितः अस्ति। उमरगां पृथ्वीराज केन्द्रं गत्वा इच्छा शीघ्रं पूर्णा भवति। अधिक पृथ्वीराज शक्ति इच्छुक कट्टर पृथ्वीराज कर्ता परमजी आदेशानुसार निरंतरम PDME यात्रां करिष्यति। उमरगां PDME यात्रा एवं रोग निवारण पृथ्वीराज कक्षा अक्टूबर 27 रविवासरः प्रातः 9:30 निमेषाः वादने उमरगां पृथ्वीराज केन्द्रे आगन्तु। मोबाइल +91 884 9969 887 सूचयिष्यति। अहं पृथ्वीराज पञ्चाङ्गे लिखितान् सर्वान् उत्सवान् वर्ग प्रेमेण आचरिष्यामि। अमावस्या अवरोध निवारण कक्षा अक्टूबर 2। आश्विन नवरात्रि विशेष शक्ति पर्व पृथ्वीराज कक्षा अक्टूबर 3 तः अक्टूबर 11 पर्यन्तम्। परमजी शोभा यात्रा एवं विद्यार्थी पृथ्वीराज कक्षा अक्टूबर 6। परमजी कृपा अवतरण दिन अक्टूबर 10। शरद पूर्णिमा अक्टूबर 16। धनतेरस अक्टूबर 29। मासिक शिवरात्रि एवं काली चौदस अक्टूबर 30। दीपावली तथा डॉक्टर अजित मंत्र दीक्षा दिन अक्टूबर 31। दशहरा पृथ्वीराज महोत्सव अक्टूबर 12 शनिवासरः अपराह्ये 1 जहांगीरपुरा SMC कम्युनिटी हॉल रांदेर रोड सूरत। अहम् अपि यथाशक्ति अस्य बृहत् वर्गस्य आयोजकः भविष्यामि। सितंबर मासे अमीक्षा माता इत्यनेन डॉक्टर अजितस्य पृथ्वीराज प्राप्तिदिन एवं उमरगां PDME यात्रा कक्षा इत्यस्य आयोजनम् अतीव सुन्दरं कृतम्। अहं तस्मात् प्रेरणाम् अपि गृहीत्वा स्वक्षेत्रे पृथ्वीराज शक्ति कार्यक्रमस्य आयोजनं करिष्यामि। अक्टोबर मासस्य प्रारब्धे
परमजी भवद्भ्यः अर्पणम्। मम भाग्यं भद्रं कुरु। अस्य कारणात् अहम् अस्य मासिकस्य परम निवेदनस्य बहुधा प्रचारं करिष्यामि। अहम् अस्मिन् मासे उत्तमं कार्यं करिष्यामि। P3Y कार्यकर्तॄणां सेवां करिष्यामि। तेषां प्रति सम्मानं करिष्यामि। सर्वेषां प्रति च उत्तमं व्यवहारं करिष्यामि। P3Y केन्द्रं स्वच्छं करिष्यामि। परमजी आज्ञाम् अनुसरिष्यामि। वर्तमानसमये अपेक्षया अधिकं सुखी, समृद्धं, शान्तं, स्वस्थम्, आनन्दितं, विनयशीलं, वीरं च कुरु। मम P3Y इत्यस्य शक्तिना सह उत्तमः अक्टोबर् मासः आसीत्। आवश्यकतानुसारम् अहं रोगस्य अथवा सङ्कटस्य सन्दर्भे मार्गदर्शनार्थ P3Y THF इत्यस्य मुख्यशाखायां सम्पर्कं करिष्यामि। 919898772036। पप्रवादशः इच्छापूर्णता एव अहं परमजी प्रति धनं यस्मिन् मुद्रायां भवन्तः अर्जयन्ति राशिः भवन्तः निर्णयं कुर्वन्ति दास्यामि अथवा परमजी प्रति 1 लीटरं जलं वा 1 पुष्पं वा अर्पयामि। पप्रवादशः इच्छा पूर्णा भवति तदा अहम् एकस्य नूतनव्यक्तिं प्रति गुड्लक् पत्रकार्ड् अर्पयिष्यामि। ऑनलाइन P3Y कक्षायां भागं गृह्यात्। P3Y वेबसाइट p3ythf.com इति स्थानं गमिष्यति। अहं मम चमत्कारिकं P3Y अनुभवं वाट्सएप् मार्गेण 1-2 मिनिट् यावत् प्रेषयिष्यामि। मम गृहे P3Y परमज्ञानपत्रिका द्वितीयवर्षस्य 5म् अङ्कः, P3Y शक्ति से अच्छा करियर, हिंदी गुजराती प्राप्स्यामि। अहम् अस्याः पत्रिकायाः वार्षिकसदस्यतां द्वितीयवर्षे गृह्णामि। इति मासिक परम निवेदनम् एवं तस्य फलं परमजी भवद्भ्यः अर्पणम्।